तस्य भगवतो अरहतो सम्मा सम्बुद्धस्स। नमो तस्य भगवतो अरहतो सम्मा सम्बुद्धस्स। नमो तस्य भगवतो अरहतो सम्मा सम्बुद्धस्स। एवं मे सुतं एकं समयं भगवान् वाराणस्यां विहरति इसिपत्ने निगदाय। तत्र को भगवान् पंचवग्ये भिक्खु आमन्त्रेसि। द्वे मे भिक्खवे अन्तापब्जितेन न सेवितव्या योचायं कामेषु कामसु कल्लिकानुयोगो। हीनो गम्मो पोतुच्चनिको अनरियो अनत्थ संहितो। योचायं अत्थ किल मतानुयोगो। दुःखो अनरियो अनत्थ संहितो। एते ते भिक्खवे उभो अन्ते अनुपगम्म मज्जिमा पटिपदा। तथागतेन अभिसम्बुद्धा। चक्षुकर्णी ज्ञानकर्णी उपसमाय अभिज्ञाय सम्बोधाय निब्बानाय संवर्तते। कतमाच सा भिक्खवे मज्जिमा पटिपदा। तथागतेन अभिसम्बुद्धा। चक्षुकर्णी ज्ञानकर्णी उपसमाय अभिज्ञाय सम्बोधाय निब्बानाय संवर्तते। अयमेव अरियो अट्टाङ्गिको मग्गो सीयतीदं सम्मादिट्ठि
सम्मा संकप्पो सम्मा वाचा सम्मा कम्मन्तो सम्मा आजीवो सम्मा वायामो सम्मा सति सम्मा समाधि अयं को सा भिक्खवे मज्जिमा पटिपदा तथागतेन अभिसंबुद्धा चक्षुकर्णी ज्ञानकर्णी उपसमाय अभिज्ञाय संबोधाय निब्बानाय संवत्ति इदं कोपन भिक्खवे दुःखं अरिय सत्यं जातिपि दुःखा जरापि दुःखा व्याधिपि दुःखो मरणंपि दुःखम् अप्येहि संपयोगो दुःखो पियेहि विपयोगो दुःखो यं पिच्चं न लभति तंपि दुःखं संकित्तेन पञ्चुपादानस्कन्धा दुःखा इदं कोपन भिक्खवे दुःख समुदयं अरिय सत्यं यायं तन्हा पूनो भविका नन्दिराग सहगता तत्र तत्र
काम तन्हा भव तन्हा विभव तन्हा इदं कोपन भिक्खवे दुःख निरोधं अरिय सत्यं यो तस्सायेव तन्हाय अशेष विराग निरोधो जागो पटिनिस्सको मुक्ति अनालयो इदं कोपन भिक्खवे दुःख निरोधगामिनी पटिपदा अरिय सत्यं अयमेव अरियो अट्ठङ्गिको मग्गो सेयतीदं सम्मादिट्ठी सम्मा संकप्पो सम्मा वाचा सम्मा कम्मन्तो सम्मा आजीवो सम्मा वायामो सम्मा सति सम्मा समाधि इदं दुःखं अरिय सच्चन्ति मे भिक्खवे पुंबे अननुस्सुतेषु धम्मेषु चक्कुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विद्या उदपादि आलोको उदपादि संकोपनिदं दुःखं अरिय सत्यं परिज्ञेयन्ति मे भिक्खवे पुंबे अननुस्सुतेषु धम्मेषु
චක්කුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විචා උදපාදි ආලෝකෝ උදපාදි තං කෝපනිදං දුක්ඛං අරිය සත්‍යං පරිඤ්ඤාතන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සතේසු ධම්මේසු චක්කුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විචා උදපාදි ආලෝකෝ උදපාදි ඉදං දුක්ඛ සමුදයං අරිය සත්‍යන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සතේසු ධම්මේසු චක්කුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විචා උදපාදි ආලෝකෝ උදපාදි පනිදං දුක්ඛ සමුදයං අරිය සත්‍යං පහතබ්බන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සතේසු ධම්මේසු උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විචා උදපාදි ආලෝකෝ උදපාදි පනිදං දුක්ඛ සමුදයං අරිය සත්‍යං පහීනන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සතේසු ධම්මේසු චක්කුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි
විජ්ජා උදපාදි ආලෝකෝ උදපාදි ඉදං දුක්ඛ නිරෝධං අරිය සච්ඡන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සුතේසු ධම්මේසු චක්කුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විජ්ජා උදපාදි ආලෝකෝ උදපාදි තංකෝපනිදං දුක්ඛ නිරෝධං ආරිය සත්‍යං සච්චිකාතබ්බන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සුතේසු ධම්මේසු චක්කුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විජ්ජා උදපාදි ආලෝකෝ උදපාදි තංකෝපනිදං දුක්ඛ නිරෝධං ආරිය සත්‍යං සච්චිකතන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සුතේසු ධම්මේසු චක්කුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විජ්ජා උදපාදි ආලෝකෝ උදපාදි ඉදං දුක්ඛ නිරෝධ ගාමිනී පටිපදා ආරිය සච්ඡන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සුතේසු ධම්මේසු චක්කුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විජ්ජා උදපාදි ආලෝකෝ උදපාදි තංකෝපනිදං දුක්ඛ නිරෝධගාමිනී පටිපදා ආරිය සත්‍යං
भावे तब्बन्ति मे भिक्खवे पुब्बे अननुस्सुतेषु धम्मेषु चक्कुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विज्ञा उदपादि आलोको उदपादि तंकोपनिदं दुःख निरोधगामिनी पटिपदा आर्य सच्चं भावितन्ति मे भिक्खवे पुब्बे अननुस्सुतेषु धम्मेषु चक्कुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विज्ञा उदपादि आलोको उदपादि यावकीवञ्च मे भिक्खवे इमेषु चतुषु आर्यसत्येषु एवन्ति परिवर्तं द्वादशाकारं यथा भूतं ज्ञानदर्शनं न सुविशुद्धं अहोसि नेव तावाहं भिक्खवे सदैव के लोके समारके सब्रह्म के सत्समनः ब्राह्मणिया भजाय सदैव मनुष्याय अनुत्तरं सम्मा सम्बोधिं अभिसम्बुद्धो पच्चन्यासिं यतो चखो मे भिक्खवे इमेषु चतुषु आर्यसत्येषु एवन्ति परिवर्तं द्वादशाकारं यथा भूतं ज्ञानदर्शनं सुविशुद्धं अहोसि
सदेवके लोके समारके सब्रह्मके सत्समनः ब्राह्मणिया पजाय सदेव मनुसाय अनुत्तरं सम्मा संबोधिं अभिसंबुद्धो पच्चन्यासिं ज्ञानञ्च पनमेदसनं उदपादि अकुप्पामे चेतो विमुक्ति अयमन्तिमा जाति नत्तिदानी पुनः भवति इदमवोच भगवान् आत्मना पञ्चवक्या भिक्खु भगवतो भासितं अभिनन्दन्ति इमस्मिञ्च पनवेयाकरणस्मिन् भञ्जमाने आयस्मतो कुण्डन्यस्य विरजं वीतमलं धम्मचक्कुं उदपादि यं किञ्चित् समुदयधम्मं सब्बं तं निरोधधम्मन्ति भवत्ति च पन भगवता धम्मचक्रे भूमा देवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् भूमानं देवानं सद्दं सुत्वा चातुं महाराजिका देवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन
वा मारेण वा ब्रह्मणा वा केन चिवा लोकस्मिन् चातुं महाराजिकानं देवानं सद्दं सुत्वा तावतिं सा देवा सद् मनुस्सावेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केन चिवा लोकस्मिन् तावतिं सानं देवानं सद्दं सुत्वा यामा देवा सद्मनुस्सावेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केन चिवा लोकस्मिन् यामानं देवानं सद्दं सुत्वा तुसिता देवा सद्मनुस्सावेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केन चिवा लोकस्मिन् तुसितानं देवानं सद्दं सुत्वा निम्मानरति देवा सद् मनुस्सावेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केन चिवा लोकस्मिन् निम्मानरतीनं देवानं सद्दं सुत्वा परनिम्मितवसवत्तिनो देवा सद्मनुस्सावेसुम्
एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् परनिम्मितवसवत्तेनं देवानं सद्दं श्रुत्वा ब्रह्मपारे सज्जा देवा सद्मनुसावेसु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् ब्रह्मपारे सज्जानं देवानं सद्दं श्रुत्वा ब्रह्मपुरोहिता देवा सद्मनुसावेसु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् ब्रह्मपुरोहितानां देवानां सद्दं श्रुत्वा महाब्रह्मा देवा सद्मनुसावेसु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् महाब्रह्मानं देवानं सद्दं श्रुत्वा परित्ताभा देवा सद्मनुसावेसु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् परित्ताबानं दे
देवानां सद्दं सुत्वा अपमानबादेवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवतितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् अपमानभानं देवानां सद्दं सुत्वा आभस्रा देवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवतितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् आभस्राणां देवानां सद्दं सुत्वा परितशुभा देवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवतितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् परितशुभानां देवानां सद्दं सुत्वा अपमानशुभा देवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवतितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् अपमानशुभानां देवानां सद्दं सुत्वा शुभखिन्नका देवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवतितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा
लोकस्मिन् सुबकिन्हकानां देवानां सद्दं सुत्वा वेहप्पला देवा सद्दमनुसावेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् वेहप्पलानं देवानं सद्दं सुत्वा अविहादेवा सद्दमनुसावेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् अविहानं देवानं सद्दं सुत्वा अतप्पा देवा सद्दमनुसावेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् अतप्पानं देवानं सद्दं सुत्वा सुदस्सा देवा सद्दमनुसावेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् सुदस्सानं देवानं सद्दं सुत्वा सुदस्सी देवा सद्दमनुसावेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा
ब्रह्मणा वा केनचिवा लोकस्मिन् ते सुदस्सेनं देवानं सद्दं सुत्वा अकनिष्ठका देवा सद्दमनुसावेसु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् ते इतिहतेन खनेन तेन मुहूर्तेन याव ब्रह्मलोका सद्दो अभुगज्जे अयञ्च दशसहस्री लोकधातु संकम्पे संपकम्पे संपवेदे अपमानोच उलारो ओभासो लोके पातुर्होसि अतिकम्म देवानं देवानुभावन्ति अतको भगवा उदानं उदानेसि अन्यासिवत भो कुण्डन्यो अन्यासिवत भो कुण्डन्योति इति हिदं आयस्मतो कुण्डन्यस्य अन्या कुण्डन्यो त्वेव नाम अहोसि